श्रीदुर्गाकवचं विनियोगः ॐ अस्य श्रीचण्डीकवचश्च ब्रह्मऋषिः अनुष्टुच्छन्दः चामुण्डादेवता अगन्याशोक्तमातरो बीजं दिगबन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तसतीपाठगत्वेन विनियोगः ॐ नमश्चण्डिकायै मारिकण्डेयुवाच परं लोके सर्वरक्षाकरणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामहः ब्रह्मोवाच अस्ति गुह्यं तमम् विप्रा सर्वभूतोपकारकं देव्या श्लोकवचम्पूर्ण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रे च द्वितीयं ब्रह्मचारणे तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रेति महागौरीति चाष्टमम् नवमं सिद्धी दात्री च नवदुर्गा प्रकृतीता उक्ता नेतानि नामानि ब्रह्मणेवा महात्मनः अग्निना दय्य मानस्तो शत्रु मध्यगतो रणे विशमे दुर्गमे च एव हरिजाता जायते केकं च संकटे दापतम पश्य पाश्यामि शोक दुःख वयम् नहि ये स्वभक्त स्मृता नोन वृद्धि प्रजाले ये तमरती देंेशी रक्षेता संशय प्रेत संस्था वाराही बाराही महिषासन ऐद्री माहेश्वरी वैष्णवी गुड़ा महेश्वरी वृसारूढ़ कौमारीखिवाहना पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वः सर्वयोगसमन्वितः नानाभरणसौभाढ्या नानारत्नो पशोभितः दृश्यन्ते रथमारूढा देव्या क्रोधाशमाकुलः सङ्खं चक्रं गदां शक्तिं हलं चामुशलायुधं केटकं तोमरं चैव परशुम्पाशमेव च पुन्तायुधं त्रिशूलं च साङ्ग्रमायुधमोत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्थं देवानां च हिताय वै नमस्ते स्तु महारौद्रे पराक्रमे महाबले महोत्साये महाभयविनाशनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवरदनि प्राच्यां रक्षतु मामीन्द्रि आग्न्यामग्निदेवता दक्षिणेऽवतु वाराहि नैरित्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद् वायव्यां उदीच्यां पातु कौमारी एषम्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षे दस्ता वैष्णवी तथा एवं दशदिशो रक्षे चामुण्डासववाहना जया मे चाग्रता पातु विजया पातु पृष्ठतः अजिता पामपार्श्वे तु दक्षिणे च चापराजिता शिखामुद्योतिनी रक्षे धुमामूर्धेन व्यवस्थितां मालाधरि लला ब्रुवोरक्षे यशनी च्रुवोर्म्ये यम घंटा च नाशिके सखनी चक्षुषर्म्ये श्रोत्रोर्द्वार कपोल कालिकारक्षे का कर्णमूले तो शक नाशिकायां सुगंधा उत्तरों चर्चिका अधरे चाता कला जीवायां चा सरस्वती दंतान रक्ष कौम कंठदेशे तु चंडिका घंटि चिंत्र घंटा च महामाया चालुके काम चिबक्रक्षे वाचम मे सर्वमंगला ग्रीवायां भद्रकाी पृष्ठवंशे धनुर्धरि नीलग्रीवा बहि कण्ठे नलिकां नलिकूबरी स्कन्दयो खड्गनी रक्षेत् बाहूमे वज्रधारणी हस्तयो दण्डनि रक्षेत् अम्बिका चाङ्गुलीषुचा नाकाञ्चुलेश्वरि रक्षेत् कुक्षो कुलेश्वरी हस्तनो रक्षेन् महादेवी मनः शोकविनाशनि हृदये ललिता देवी उदरे नाभोच कामनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामेटं कामे गुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनि जे महाबलारक्षेत् सर्वकामप्रदायिनि गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुले सुश्री रक्षेत् पादा नखान्तष्टाकराली च केषाञ्चेर्द्वरिकेशनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमच्चावशां शान्या मेदांशि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नकज्ज्वाला मेद्या दिशो शुक्रं ब्रह्माणि मे रक्षे। छायं क्षत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षन्मे धर्मधारणे प्राणापानो तथा व्यान मुदानं चाश्मानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च सप्ते स्पर्शे च योगिनि सत्त्वं रजस्तमश्चैव रक्षन्नारायणी सदा आयो रक्षतु वाराहि धर्मं रक्षतु वैष्णवी यशः कीर्ति च लक्ष्मी च धनं भिद्या चक्रिणे गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पौत्रान् रक्षेन् महालक्ष्मीन् भाज्यां रक्षतु भैरवे पन्तानां शुभदा रक्षेन् मार्गं क्षेम करे तथा राजद्वारे महालक्ष्मीर् विजया सर्वथा स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तो, तत्सर्वं रक्ष मे देवी जयन्ति पापनासनि पदमेकं न गच्छेतो यदि क्षेच्छो भवात्मना कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिका यं यं चिन्तयति कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्रापश्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेश्व पराजितः त्रैलोक्यतो भवेत् पूजयः कवचेन वृतः पुमान् इदं तो देव्यः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नेत्रं त्रिशन्ध्यं श्रद्धयन्विता दैवे कला भवेत्तश्च त्रैलोक्य स्वपराजितः पर्षतं साग्रम् अमृत्यो विवर्जिता नश्यों लूता शर्भे लूतास्फोटकादय स्थवर जंगम चिमं चाप्य यदुषम अभिचारणी सर्वाणी मंत्रयंत्रण भूतले गोचरा खेचरा जलजाशोपदेशिकोमाला डाकिनी शिनी तथा अंतरिक्ष चरा घोरा डाकिन्य महाबल ग्रहभूता पिशा यक्षगंधर्वराक्षसा ब्रह्म राक्षसेताल कूष्मा भैैरवादय नश्यो दर्शनाथ कवचे हृदय संचिते मंडोन्नतिर्भव जाघ तेजोवृत्ते करं परं यशावर्दते सोपि कीर्ते मण्डितभोतले जपेत् सप्तसतीं चण्डीं कृत्वा तो कवचं पुरा यावद्भोमण्डलं धत्ते शशैलवनकाननं तावत् तिष्ठति मे दिव्यां शन्तति पुत्रपौत्रिके देहान्ते परमं स्थानं यत्सुरेरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ